एकात्मता स्तोत्रम्। ॐ सच्चिदानन्दरूपाय ॐ सच्चिदानन्दरूपाय नमोऽस्तु परमात्मने। ज्योतिर्मयस्वरूपाय विश्वमाङ्गल्यमूर्तये। प्रकृतिः पञ्चभूतानि ग्रहालोकास्वरास्तथा दिशः कालश्च सर्वेषां सदा कुर्वन्तु मङ्गलम्। रत्नाकराधौतपदां हिमालयकिरीटिनीं ब्रह्मराजर्षिरत्नाढ्यां वन्दे भारतमातरम्। महेन्द्रो मलयः सह्यो देवतात्मा हिमालयः। ध्येयो रैवतको विन्ध्यो गिरिश्चारावलिस्तथा। गङ्गा सरस्वती सिन्धुर्ब्रह्मपुत्रश्च गण्डकी। कावेरी यमुना रेवा कृष्णा गोदा महानदी। अयोध्या मथुरा माया काशी काञ्ची अवन्तिका। वैशाली द्वारिका ध्येया पुरी तक्षशिला गया। प्रयागः पाटलीपुत्रं विजयानगरं महत्। इन्द्रप्रस्थं सोमनाथः तथा अमृतसरः प्रियम्। चतुर्वेदाः पुराणानि सर्वोपनिषदस्तथा। रामायणं भारतञ्च गीता सद्दर्शनानि च। जैनागमस्त्रिपिटका गुरुग्रन्थः शताङ्गिरः। एषः ज्ञाननिधिः श्रेष्ठः श्रद्धेयो हृदि सर्वदा। अरुन्धत्यनसूया च सावित्री जानकी सती। द्रौपदी कण्णगी गार्गी मीरा दुर्गावती तथा। लक्ष्मीरहल्या चेन्नम्मा रुद्रमाम्बा सुविक्रमा। निवेदिता शारदा च प्रणम्या मातृदेवताः। श्रीरामो भरतः कृष्णो भीष्मो धर्मस्तथार्जुनः। मार्कण्डेयो हरिश्चन्द्रः प्रह्लादो नारदो ध्रुवः। हनुमाञ्जनको व्यासो वसिष्ठश्च शुको बलिः। दधीचि विश्वकर्माणौ पृथुवाल्मीकिभार्गवाः। भगीरथश्चैकलव्यो मनुर्धन्वन्तरिस्तथा। शिबिश्चरन्ति देवश्च पुराणोद्गीतकीर्तयः। बुद्धा जिनेन्द्रा गोरक्षः पाणिनिश्च पतञ्जलिः। शङ्करो मध्वनिम्बार्कौ श्रीरामानुजवल्लभौ। झूले लालोथ चैतन्यः तिरुवल्लुवरस्तथा। नायन्मारालवाराश्च कम्बश्च बसवेश्वर। देवलो रविदासश्च कबीरो गुरुनानकः। नरसिंहतुलसीदासो दशमेशो दृढव्रतः। श्रीमत्शङ्करदेवश्च बन्धुसायणमाधवौ। ज्ञानेश्वरस्तुकारामो रामदासः पुरन्दरः। बिरसा सहजानन्दो रामानन्दस्तथा महान्। वितरन्तु सदैवैते दैवीं सद्गुणसम्पदम्। भर्तर्षिकालिदासः श्रीभोजो जकणस्तथा। सूरदासस्त्यागराजो रसखानश्च सत्कविः। रविवर्मा भातखण्डे भाग्यचन्द्रः स भूपति। कलावन्तश्च विख्याता स्मरणीया निरन्तरम्। अगस्त्यः कम्बुकौण्डिन्यौ राजेन्द्रश्चोलवंशजः।
अशोकः पुष्यमित्रश्च खारवेलः सुनीतिमान् चाणक्यचन्द्रगुप्तौ च विक्रमः शालिवाहनः समुद्रगुप्तः श्रीहर्षः शैलेन्द्रो बप्परावलः लाचित् भास्करवर्मा च यशोधर्मा च हूणजित् श्रीकृष्णदेवरायश्च ललितादित्य उद्बलः मुसनूरिनायकौ तौ प्रतापः शिवभूपतिः रणजित्सिंह इत्येते वीरा विख्यातविक्रमाः वैज्ञानिकाश्च कपिलः कणादः सुश्रुतस्तथा चरको भास्कराचार्यो वराहमिहिरः सुधी नागार्जुनो भरद्वाज आर्यभट्टो बसुर्बुधः ध्येयो वेङ्कटरामश्च विज्ञारामानुजादयः रामकृष्णो दयानन्दो रवीन्द्रो राममोहनः रामतीर्थोऽरविन्दश्च विवेकानन्द उद्यशाः दादाभाई गोपबन्धुः तिलको गान्धिरादृताः रमणो मालवीयश्च श्रीसुब्रह्मण्यभारती सुभाषः प्रणवानन्दः क्रान्तिवीरो विनायकः ठक्करो भीमरावश्च फुले नारायणो गुरुः सङ्घशक्तिप्रणेतारौ केशवो माधवस्तथा स्मरणीयाः सदैवैते नवचैतन्यदायकाः अनुक्ता ये भक्ताः प्रभुचरणसंसक्तहृदयाः अनिर्दिष्टा वीरा अधिसमरमुध्वस्तरिपवः समाजोद्धरतारः सुहितकरविज्ञाननिपुणाः नमस्तेभ्यो भूयात् सकलसुजनेभ्यः प्रतिदिनम् इदमेकात्मता स्तोत्रं श्रद्धया यः सदा पठेत् स राष्ट्रधर्मनिष्ठावान् अखण्डं भारतं स्मरेत्। भारत माता की जय।